श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 2उत्तरशततमः सर्गः। शक्त्या विनिहतं दृष्ट्वा रावणेन बलीयसा लक्ष्मणं समरे शूरं रुधिरौघपरिप्लुतम् स दत्त्वा तुमुलं युद्धं रावणस्य दुरात्मनः विसृजन्नेव बाणौघान् सुषेणं वाक्यमब्रवीत्। येष रावणवीर्येण लक्ष्मणः पतितः क्षितौ सर्पवद्वेष्टते वीरः मम शोकम् उदीरयन्। शोणितार्द्रमिमं वीरं प्राणैरिष्टतमं मम पश्यतो मम का शक्तिः योद्धुं पर्याकुलात्मनः। अयं स समरश्लाघी भ्राता मे शुभलक्षणः यदि पञ्चत्वमापन्नः प्राणैर्मे किं सुखेन च। लज्जतीव हि मे वीर्यं भ्रस्यतीव कराद्धनुः सायका व्यवसीदन्ति दृष्टिर्बाष्पवशं गता। अवसीदन्ति गात्राणि स्वप्नयाने नृणामिव चिन्ता मे वर्धते तीव्रा मुमूर्षा चोपजायते। भ्रातरं निहतं दृष्ट्वा रावणेन दुरात्मना विनिष्टनन्तं दुःखार्तं मर्मण्यभिहतं भृशम्। राघवो भ्रातरं दृष्ट्वा प्रियं प्राणं बहिश्चरं दुःखेन महताविष्टः ध्यानशोकपरायणः। परं विषादमापन्नः विललापाकुलेन्द्रियः। न हि युद्धेन मे कार्यं नैव प्राणैर्न सीतया भ्रातरं निहतं दृष्ट्वा लक्ष्मणं रणपांशुषु। किं मे राज्येन किं प्राणैः युद्धे कार्यं न विद्यते यत्रायं निहतः सेते रणमूर्धनि लक्ष्मणः। देशे देशे कळत्राणि देशे देशे च बान्धवाः तं तु देशं न पश्यामि यत्र भ्राता सहोदरः। इत्येवं विलपन्तं तं शोकविह्वलितेन्द्रियं विवेष्टमानं करुणम् उच्छ्वसन्तं पुनः पुनः रामम् आश्वासयन् वीरः सुषेणो वाक्यमब्रवीत्। न मृतोऽयं महाबाहो लक्ष्मणो लक्ष्मीवर्धनः न चास्य विकृतं वक्त्रं नापि स्यावं न निष्प्रभम्। सुप्रभं च प्रसन्नं च मुखम् अस्याभिलक्ष्यते पद्मरक्ततलौ हस्तौ
सुप्रसन्ने च लोचने। एवं न विद्यते रूपं गतासूनां विशाम्पते। दीर्घायुषस्तु ये मर्त्याः तेषां तु मुखमीदृशम्। नायं प्रेतत्वमापन्नः लक्ष्मणो लक्ष्मीवर्धनः। मा विषादं कृथा वीरा सप्राणोऽयम् अरिन्दमः। आख्यास्यते प्रसुप्तस्य स्रस्तगात्रस्य भूतले। सोच्छ्वासं हृदयं वीरा कम्पमानं मुहुर्मुहुः। एवमुक्त्वा तु वाक्यज्ञः सुषेणो राघवं वचः। हनुमन्तम् उवाचेदं हनुमन्तम् अभित्वरन्। सौम्य शीघ्रमितो गत्वा शैलं वोषधिपर्वतम्। पूर्वं ते कथितो योऽसौ वीरजाम्बवता शुभः। दक्षिणे शिखरे तस्य जातां वोषधिमानया। विशल्यकरणीं नाम विशल्यकरणीं शुभां। सवर्णकरणीं चापि तथा सञ्जीवनीमपि। सन्धानकरणीं चापि गत्वा शीघ्रमिहानया। सञ्जीवनार्थं वीरस्य लक्ष्मणस्य महात्मनः। इत्येवमुक्तो हनुमान् गत्वा चौषधिपर्वतम्। चिन्ताम् अभ्यगमत् श्रीमान् अजानंस्तां महौषधिम्। तस्य बुद्धिः समुत्पन्ना मारुतेरमितौजसः। इदमेव गमिष्यामि गृहीत्वा शिखरं गिरेः। अस्मिन् हि शिखरे जातां वोषधीं तां सुखावहां। प्रतर्केणावगच्छामि सुषेणोऽप्येवमब्रवीत्। अगृह्य यदि गच्छामि विशल्यकरणीमहं। कालात्ययेन दोषः स्यात् वैक्लव्यं च महद्भवेत्। इति सञ्चिन्त्य हनुमान् गत्वा क्षिप्रं महाबलः। आसाद्य पर्वतश्रेष्ठं त्रिः प्रकम्प्य गिरेः शिरः। फुल्लनानातरुगणं समुत्पाट्य महाबलः। गृहीत्वा हरिशार्दूलः हस्ताभ्यां समतोलयत्। स नीलमिव जीमूतं तोयपूर्णं नभस्थलात्। आपपात गृहीत्वा तु हनुमान् शिखरं गिरेः। समागम्य महावेगः सन्न्यस्य शिखरं गिरेः। विश्रम्य किञ्चिद्धनुमान् सुषेणम् इदमब्रवीत्। ओषधिं नावगच्छामि तामहं हरिपुङ्गवा। तदिदं शिखरं कृत्स्नं गिरेस्तस्याहृतं मया। एवं कथयमानं तं प्रशस्य पवनात्मजं। सुषेणो वानरश्रेष्ठः जग्राहोत्पाट्य चौषधिम्। विस्मितास्तु बभूवुस्ते रणे वानरराक्षसाः।
दृष्ट्वा हनुमतः कर्म सुरैरपि सुदुष्करम् ततः संक्षोदयित्वा ताम् ओषधीं वानरोत्तमः लक्ष्मणस्य ददौ नस्तः सुषेणः सुमहाद्युतेः सशल्यस्तां समाघ्राय लक्ष्मणः परवीरः विशल्यो विरुजः शीघ्रम् उदतिष्ठन्महीतलात् तमुत्थितं ते हरयः भूतलात् प्रेक्ष्य लक्ष्मणं साधु साध्विति सुप्रीताः सुषेणं प्रत्यपूजयन् ये ह्येहीत्यब्रवीद्रामः लक्ष्मणं परवीरः सस्वजे स्नेहगाढं च बाष्पपर्याकुलेक्षणः अब्रवीच्च परिष्वज्य सौमित्रिं राघवस्तदा दिष्ट्या त्वां वीर पश्यामि मरणात् पुनरागतम् न हि मे जीवितेनार्थः सीतया चापि लक्ष्मण को हि मे विजयेनार्थः त्वयि पञ्चत्वमागते इत्येवं वदतस्तस्य राघवस्य महात्मनः खिन्नः शिथिलया वाचा लक्ष्मणो वाक्यमब्रवीत् तां प्रतिज्ञां प्रतिज्ञाय पुरा सत्यपराक्रमा लघुः कश्चिदिवासत्वः नैवं वक्तुमिहार्हसि न हि प्रतिज्ञां कुर्वन्ति वितथां साधवो नघ लक्षणं हि महत्त्वस्य प्रतिज्ञापरिपालनम् नैरास्यम् उपगन्तुं ते तदलं मत्कृते नघ वधेन रावणस्याद्य प्रतिज्ञाम् अनुपालय न जीवन् यास्यते शत्रुः तव बाणपथं गतः नर्दतस्तीक्ष्णदंष्ट्रस्य सिंहस्येव महागजः अहं तु वधमिच्छामि शीघ्रमस्य दुरात्मनः यावदस्तं न यात्येषः कृतकर्मा दिवाकरः यदि वधमिच्छसि रावणस्य संख्ये यदि च कृतां त्वमिहेच्छसि प्रतिज्ञां यदि तव राजवरात्मजाभिलाषः कुरु च वचो मम शीघ्रमद्य वीर इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 200तमः सर्गः।